स्खलितपादानां भूमिरेवावलम्बनम् त्वयि जातापराधानां त्वमेव शरणं शिवे। शिवः शक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यं हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीया सम्पासुं तव चरणपङ्केरुहभवं विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम्। वहत्तेन शौरिः कथमपि सहस्रेण शिरसां हरसंक्षुद्येनं भजति भसितोत्थूलनविधिम्। जडानां चैतन्यस्तबकमकरन्द श्रुतिझरी। दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्यामभयवरदो दैवतगण त्वमेकानैवासि प्रकटितवराभीत्यभिनया। भयात्रातुं दातुं फलमपि च वाञ्छा समधिकम् शरणिडे लोकानां तव हि चरणावेव निपुणो। जनसौभाग्यजननी पुराणारि भूत्वा पुररिपुमपि शोभमननत्। स्मरोऽपि त्वां नत्वारति नरनलेहे नवपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम्। धनुपुष्पं मौर्वी मधुकरमयी पञ्चविशखा वसन्तः सामन्तो मलयमरुदायो धनरथ। तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजयते। कणत्काञ्चीदामाकरिकलभकुम्भस्तननता परिक्षीणा मध्ये परिणत शरच्चन्द्रदना। धनुर्बाणान् पाशं सृणिमपि दधाना करतले पुरस्तादास्तां नः पुरमथितुराहो पुरुषिका। सुधा सिन्धोर्मध्ये सुररिटपि वाटी परिरुते मणिद्वीपे नीपोपवनमतिचिन्तामणिगृहे। शिवाकारे मञ्चे परमशिवपर्यं कनिलयां भजन्ति त्वां धन्या कतिचन चिदानन्दलहरीम्। महीमूलाधारे कमपि मणिपूरे हुतरहं स्थितो स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि। मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सह रहसि पत्या विहरसे। सुधाधारा सारेश्चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नायमहसः।
अवाप्य स्वां भूमिं भुजगनिभमधुहुष्टवलयम् स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोर्नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाशत्रिवलय त्रिरेखाभिः सार्धं तव शरणकोणः परिणता त्वदीयं सौन्दर्यं तु हि नगरकन्ये कुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौत्सुक्यादमरललना यान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिशसायुज्य पदवीं नरं वर्षीयासं नयनविरसं नरमसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः कुचकलशविस्रस्तसिचया हठात्रुट्टत्काञ्चो विगलितदुकूलायुवतयः क्षितौ षट्पञ्चाशद्विसमधिकपञ्चाशदुदके हुताशे द्वाषष्टिश्चतुरधिकपञ्चाशदनिले दिवि द्विशत्रिंशन्मनसि च चतुष्षष्टिरिति ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राणस्फटिकघटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरिमधुरीणा भणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्चि प्रेयस्यास्तरुणतरशृङ्गारलहरी गभीराभिर्वाक्भिर्विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरणी तनुच्छायाभिस्ते तरुणतरणिश्रीसरणिभिः दिवं सर्वामुर्वीमरुणिमनिमग्ना स्मरति यः भवन्त्यस्य त्वनहरिणशालीननयना सहोर्वश्यावश्याः कति न गीर्वाणगणिकार मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलाम् ससद्यः संक्षोभं नयति वनिता नित्यति लघु त्रिलोकीमप्याशु भ्रमयति रविन्दुस्तनयुगाम् किरन्तीमङ्गेभ्यः किरणनिकुरम्बामृतरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव
वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारसिरया तटिल्लेखातन्वीं तपनशशिवैश्वानरमयी निषण्णां षण्णामप्युपरि कमलानां कलाम् महापद्माटव्यामृदितमलमायेन मनसा महान्तः पश्यन्तो दधति परमाह्लादलहरी भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा मिति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवी मुकुन्द ब्रह्मेन्द्रस्फुटमकुटनीराजितपदाम् त्वया हिर्त्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोरपरमपि शङ्केहितमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवतिरुद्र कशपयते तिरस्कुर्वन्नेतत्समपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिव स्तवास्भ्यामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता हेते शश्वन्मुकुलितकरोत्तंसमकुटाः विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनम् वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहार्यस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पः शिल्पं सकलमपि मुद्रा विरचना गति प्रादक्षिण्यक्रमणमशनाद्याहुतिविधि प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्या पर्यायस्तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरां मृत्युहरिणी विपद्यन्ते विश्वे विधिशतमघाद्यादिविशदः करालं यक्ष्वेलं कबलितवतः कालकलना न शम्भोस्तन्मूलं तव जननिताट्टं कमहिमा किरीटं वैरिञ्चं परिहरपुरः कैटभभिदः कठोरे कोटीरे स्खलसि जहि जम्भारिमुकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते सदेहोद्भूताभिर्गृणिभिर्णिमाद्याभिरभितो निषेव्ये नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतो महासंवर्ताग्निर्विरचयति निराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं स्थितस्तत्तत्सिद्धिप्रसवपरतन्त्री पशुपतिः पुनस्त्वन्निर्बन्धादखिलपुरुषार्थैकघटना
स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदम् शिवः शक्तिः कामः क्षितिरथरविः शीतकिरणः स्मरोहस्सः शक्रस्तदनु च परामारहरयः अमीरिल्लेखाभिस्तिसृभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनि लक्ष्मीं त्रितयमिदमादो तव मनो निधायैके नित्ये निरवधि महाभोगरसिका भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्त सुरभिघृतधाराहुतिशतैः शरीरं तं शम्भो शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषीत्ययमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायान्न हि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवतिभावेन बिभृशे तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परिचिता यमाराध्यन् भक्त्या रविशशुचीनामविषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमानव्यवसिताम् ययोः कान्त्यायान्त्याः शशिकिरणसारूप्यसरणे विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेहस्त्वद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यां परिणति यदा दत्ते दोषात् गुणमखिलमद्भयैव तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवत्तं जननि महती ताञ्च समयम् यदा लोके लोकान् दहति महति क्रोधकलिते दयाद्राया दृष्टि शिशिरमुपचारं रचयति टटित्वन्तं शक्त्यातिमिरपरिपन्थिफुरणया स्फुरन्नानारत्नाभरणपरिणद्धेत्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षं तं हरमिहिरतप्तं त्रिभुवनम् तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् जनकजनीमज्जगदिदं गतेर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हेमं हिमगिरिसुते कीर्तयति यः
सनीडे अच्छायाच्छुरणशबलं चन्द्रशकलं धनुः शौनासीरं किमिति न निबध्नाति धीषणम् धुनोतु ध्वान्तन्नस्तुलितदलितेन्दीवरवनं घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्भं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन्मन्ये वलमथनवाटिविटपिनम् तनोतु क्षेमन्नस्तव वदनसौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ति सिन्दूरं प्रबलकबरी भारतिमिर विशाम्बृन्दैर्बन्दीकृतमिव नवीनार्ककिरणम् अराले स्वाभाव्यादलिकलभसश्रीभिरलक परितन्ते वक्त्रं परिहसति पङ्केरुहरुचिम् दरस्मेरे यस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगन्धौमाद्यन्ति स्मरदहनचक्षुर्मधुलिह ललाटं लावण्यद्युतिविमलमाभाति तव य दद्धितीयं तन्मन्ये मकुटघटितं चन्द्रशकलम् विपर्यासन्न्यासादुभयमपि सम्भूय च मिथः सुधालेपस्यूतिः परिणमति राकाहिमकरः भ्रुवो भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् धनुर्मन्ये सवेतरकरगृहीतं रतिपते प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहसूते सव्यं तव नयनमर्कात्मकतया त्रियामां वामं ते सृजति रजनीनायकतया तृतीया ते दृष्टिर्दरदलितहेमाम्बुजरुचि समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीम् विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयै कृपाधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगढविस्तार विजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते कवीना सन्दर्भस्तबकमकरन्दैकरसिकम् कटाक्षव्याक्षेपभ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरला वसूया संसर्गादलिकनयनं किञ्चिदरुणम् शिवे शृङ्गारार्ताततितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखीषु स्मेराते मयि जननी दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुत इव पक्ष्माणि दधति पुराम्भेतुश्चित्तपृशमरसविद्रावणफले इमे नेत्रे गोत्राधरपतिकुलोत्तंसकलिके तवाकर्णाकृष्टस्मरशरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्रत्रितयमिदुमीशानदयिते पुनः स्रष्टुं देवान् द्रुहिणहरिरुद्रानुपरतान् रजः सत्त्वं बिभ्रत्तम् इति गुणानां त्रयमिव
पवित्रीकर्तुं नः पशुपतिपराधीन हृदये दयामित्रैर्नेत्रैररुणधवलश्यामरुचिभिः नदः शोणो गङ्गातपनतनयेति ध्रुवममु त्रयाणां तीर्थानामुपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधरराजन्यतनये त्वदुन्मेषा जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनयनपैशून्यचकिता निलीयन्ते तोये नियतमनिमेषा शफरिका इयं च श्रीर्बद्धच्छदपुटकवाटं कुवलयं जहाति प्रत्यूषे निशि च विघटय्य प्रविशति दृशाद्राघीयस्यादरदलितनीलोत्पलरुचा दवीयांसं दीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने वा हरमे वा समकरनिपातो हिमकरः अरालते पालियुगलं गराजनन्द्यतनये न केशामाधत्ते कुसुमशरकोदण्डकुतुकम् तिरश्चीनो यत्र शवनपथमुल्लङ्घ्य विलस न पाङ्गव्यासङ्गो दिशति शरसन्धानधिषणम् स्फुरद्गण्डाभोगप्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम् यमारुह्य द्रुह्यत्यवनिरथमर्केन्दुचरणं महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्या सूक्तिर्मृतलहरी कौशलहरी पिबन्त्या शर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारश्लाघाचलितशिरसः कुण्डलगणो झणत्कारैस्तारैः प्रतिवचनमाचष्टैव ते असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयफलतु फलमस्माकमुचितम् वहन्नन्तरमुक्ता शिशिरतरनिश्वासगलितं समर्थ्यायत्तासां बहिरपि च मुक्तामणिधरः प्रकृत्या रक्तायास्तव सुदति दन्तच्छदरुचे प्रवक्ष्ये सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्बप्रतिफलनरागादरुणितं तुलामध्यारूढों कथमिव विलज्जेत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पीबताम् चकोराणामासीदतिरसतया चञ्चुजडिमा अतस्ते शीतांशोरमृतलहरीमं पिबन्ति सच्छन्दं निशि निशि भृशं काञ्जिकधिया अविश्रान्तं पत्युर्गुणगणकथाम्रेण जपा जपा पुष्पच्छाया तव जननी जिह्वा जयति सा यदग्रासीनायः स्फटिकदृशदच्छच्छविमयी सरस्वत्या मूर्ति परिणमति माणिक्यवपुषा रणे जित्वा दैत्यानपहितशिरस्त्रैः कवचिभिः
निवृत्तैश्चण्डांशत्रिपुरहरनिर्माल्यविमुखै विशाखेन्द्रोपेन्द्रै शशिविशदकर्पूरशकला विलीयन्ते मातस्तव वदनताम्बुलकबला विपञ्चा गायन्ती विविधमपदानं पशुपते त्वयारब्धे वक्तुं चलितशिरसा साधुवचने तदीयैर्माधुर्यैरपलपिततन्त्री कलरवां निजां वीणां वाणी निचुलयति चोलेन निभृतम् कराग्रेण स्पृष्टं तुहिनगिरिणा वत्सलतया गिरीशेनोदस्तं मुहुरधरपानाकुलतया करग्राह्यं शम्भोर्मुखमुकुरवृन्तं गिरिसुते कथं करं ब्रूमस्तव चिबुकमापम्यरहितम् भुजाश्लेषान् नित्यं पुरदमयितो कण्टकवती तव ग्रीवा धत्ते मुखकमलनालश्रियमियम् स्वतः श्वेता काला गुरुबहुलजम्बालमलिना मृणालीलालित्यं वहति यदधोहारलतिका गले रेखास्तिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानद्ध प्रगुणगुणसङ्ख्या प्रतिभुव विराजन्ते नानाविधमधुररागाकरभुवा त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते मृणालीं मृद्वीनां तव भुजलतानाचतसृणां चतुर्भिः सौन्दर्यं सरसिजभवस्तौतिवदनैः नखेभ्यः सन्त्रस्सन् प्रथममथनादन्धकरिपो चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया नखानामुद्योतैर्नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयाम कथमुमे कयाचित्वा सौम्यं भजतु कलया हन्तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारश्छणम् समं देवि स्कन्दद्विपवदनपीतं स्तनयुगं तवेदं न खेदं हरतु सततं प्रस्नुतमुखम् यदालोक्याशङ्काकुलितहृदयो हासजनक स्वकुम्भौ हेरम्ब परिमृशति हस्तेन झटिति अमुते वक्षोजावमृतरसमानिक्यकुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसि न पिबन्तौ तौ यस्माद्विदितवधूसङ्गरसिकौ कुमारावत्यापि पिरददनक्रौञ्चदलनौ वहत्यम्बस्तम्बेरमदनुजकुम्भप्रकृतिभिः समारब्धां मुक्तामणिभिरमलां हारलतिकाम् कुचाभोगो बिम्बाधररुचिभिरन्त शबलितां प्रतापव्यामिश्रां पुरदमीतु कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीना प्रौढानामजनिकमनीयः कवयिता हरक्रोधज्वालावलिभिर्वलिरेण वपुषा गभीरे तेनाभि
मध्ये सरसि कृतसङ्गो मनसि च समुत्तस्थौ तस्मादचलतनये धूमलतिका जनस्ता जानीते तव जननि रोमावलिरिति यदेतत्कालिन्दी तनुतरतरङ्गाकृति शिवे कृशे मध्ये किञ्चित् जननि तव यद्भाति सुधियाम् विमरदादन्योन्यं कुचकलशयोरन्तर्गतं तनुभूतं व्योम प्रविशदिवनाभिं कुहरिणीं स्थिरो गङ्गावरतस्तनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमशरतेजोहुतभुज रते लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेर्गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्तेर्नारी तिलकशनकैस्तृट्यत इव चिरन्ते मध्यस्य त्रुटिततटिनी तीरतरुणा समावस्थास्थिं नो भवतु कुशलं शैलतनये कुचौ सत्यस्विद्यत्तटघटितकूर्पासविदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गादलमिति वलगनं तनुभुवा त्रिधानद्धं देवि त्रिवलिलवलिवल्लिभिरिव गुरुत्वं विस्तारं क्षितिधरपतिः पार्वती निजा नितम्बादाच्छिद्य त्वयि हरणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमती नितम्बप्राग्भार स्थगयति लघुत्वं नयति च करीन्द्राणां शुण्डान् कनककदलीकाण्डपटले मुभाभ्यामुरुभ्यामुभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्युः प्रणति कठिनाभ्यां गिरिसुते विधिग्लेजानुभ्यां विबुधकरिकुम्भद्वयमसि पराजेतुं रुद्रं विगुणशरगर्भौ गिरिसुते निशङ्गौ जङ्घेते विषमविशखो बाढमकृत यदग्रे दृश्यन्ते दशशरफलाः पादयुगली नखाग्रच्छद्मानः सुरमकुटशाणैकनिशिता श्रुतिना मूर्धानो दधति तव यौ शेखरतया ममापेतौ मातशिरसि दयया धेहि चरणौ ययोः पाद्यं पाथः पशुपतिजटाचूटतटिनी ययो लाक्षा लक्ष्मीररुणहरिचूडामणिरुचि नमो वाकं ब्रूमो नयनरमणीयाय पदयो स्तवास्मै तुन्द्वाय स्फुटरुचिरसालक्तकते असूयत्यत्यन्तं यदभिहननाय स्पृहयते पशूनामीशान प्रमदवनकङ्केलितरवे मृषा कृत्वा गोत्रस्खलनमथवे लक्षणमितं ललाटे भरतारं चरणकमले ताडयति ते चिरादन्तः शल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाण किलिकिलितमीशानरिपुणा हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरो
निशाया निद्राणं निशिचरमभागे च विशदा वरं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम् पदं ते कीर्तिनां प्रपदमपदं देवि विपदं कथं नीतं सदुभिः कठिनकमठि कर्परतुलम् कथं वा बाहुभ्यामुपयमनकाले पुरभिदा यदा दायन्यस्तं दृशति दयमानेन मनसा नखैर्नाकस्त्रीणां करकमलसङ्कोचशशिभिः स्तरूणां दिव्याणां हसतैव ते चण्डिचरणौ फलानि स्वस्थेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशमह्नाय ददतो ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशी ममन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारस्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरण षच्चरणताम् पदन्यासक्रीडा परिचयमिवारब्धु मनसः स्खलन्तस्ते खेलं भवनकलहंसा न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीरररणित चलादाचक्षाणं चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिव स्वच्छच्छाया घटितकपट प्रच्छदपट त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरी शृङ्गारो रस इव दृशां दोग्धिकुतुकम् अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचित्ते दृशदुपलशोभा कुचतटे प्रशन्तन्वी मध्ये पृथुरुरसिजारोह विषये जगत्त्रातुं शम्भोर्जयति करुणा काचिदरुणा कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैर्मरकतकरण्डन्निबिडितम् हतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्यामर्यादा तरलकर्णानामसुलभा तथा हि ते नीता शतमखमुखा सिद्धिमतुला तव द्वारोपान्तस्थितिभिरणिमाद्याभिरमरा कलत्रं वैधात्रं कति कति भजन्ते न कवया श्रियो देव्यः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सतीनामचरमे कुचाभ्यामासङ्ग कुरवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिणगृहिणीमागमविदो हरिः पत्नीं पद्माहरसहचरीमत्रितनयाम् तुरीया कापि त्वं दुरधिगमनिः सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषी कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णेजनजलम् प्रकृत्या मूकानामपि च कविताकारणतया
सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येन वपुषा चिरोज्जीवन्नेमक्षपितपशुपाशा व्यतिकरा परानन्दाभिख्यं रसयति रसं तद्भजनवान् प्रदीपज्वालाभिर्दिवसकरनीराजनविधे सुधासूतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिर्यम् सौन्दर्यलहरिमुख्यस्तोत्रं संवार्तदायकं भगवत्पादसंक्लुप्तं पठेन्मुक्तो भवेन्नरः इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्कर भगवतः कृतौ सौन्दर्यलहरिसम्पूर्णा ॐ तत्सत्। समानीतः पद्भ्यां मणिमुकुरतामम्बरमणि भयादास्यादन्तस्तिमितकिरणश्रेणिमसृण पाठभेदः भयादास्य स्निग्धस्मितभयादास्य स्यान्तस्मित दधाति त्वद्वक्त्रं प्रतिफलनमश्रान्तविकचम् निरातङ्कं चन्द्रानिजहृदयपङ्केरुहमिव समुद्भूतस्थूलस्तनभरं मुरश्चारुहसितम् कटाक्षे कन्दर्पः कतिचन कदम्बद्युतिवपुः हरस्य त्वद्भ्रान्तिं मनसि जनयन्ति स्म विमला पाठभेदजनयामास मदनु जनयन्तः समदना जनयन्ता सुवदने भवत्या ये भक्ता परिणतिरमीषामि यमुमे निधे नित्यस्मेरे निरवधि गुणे नीतिनिपुणे निराघातज्ञाने नियमपरचित्तैकनिलये नियत्या